श्रीमद्भागवतं षष्ठस्कन्धः अध तृतीयोऽध्यायः। राजोवाच निशम्य देवस्वपठनोपवर्णितं प्रत्याह किं तान् प्रतिधर्मराजः एवं कदाज्ञो विहदान् मुरारेः नैदेशिकैर्यस्य वशे जनोऽयं यमस्य देवस्य न दण्डभङ्गः कुतश्च नर्षे श्रुतपूर्व आसीत् येदन्मुने वृच्छति लोकसंशयं न गेद्वदन्य इति मे विनिश्चितम्। श्रीशुकोवाच भगवत्पुरुषैराजन्य यां या प्रतिहतोद्यमाः पदिं विज्ञापयामाशूर्यं यमं संयमनीपतिम्। यमदूतावूचुः गतिचन्दीकशास्तारो जीवलोकश्च वै प्रभो त्रैविध्यं कुर्वतः कर्म बलाभिव्यक्तिहेतवः यदि स्युर्बहवो लोके शास्तारो दण्डधारिणः कस्य स्यादान्नवा कस्य मृत्युच्चामृतमेव वा किन्तु शास्त्रुबहुत्वे स्यात् बहूनामिक कर्मिणां शास्त्रुवमुपचारो हि यदा मण्डलवर्धिनाम् अधस्त्वमेको भूतानां शेश्वराणामधीश्वरः शास्ता दण्डधरो नृणां शुभाशुभविवेचनः तश्च ते विगतो दण्डो न लोके वर्तते धुना चतुर्भिरद्भुतैः सिद्धैर् आज्ञाते विप्रलम्बिता नीयमानं दवादेशात् अस्माभिर्याद नागृकान् व्यमोचयन् पादकिनं चित्वा पाशान् प्रसज्यते दांस्ते वेदितुमिच्छामो यदि नो मन्यसे क्षमं नारायणेत्यभिहिते मा वैरिध्याययोत्कृतं। श्रीशुकोवाच इति देवस आपृष्टः प्रजा संयमनो यमः प्रीतः स्वदूतान् प्रत्याग स्मरन् पादाम्बुजं हरेः यमवूचुः परो मतिन्यो जगस्तस्तुश्च बोधं प्रोदं पडवद्यत्र विश्वं यदं सदोश्च सिद्धिजन्म मानसाः नस्योदवत्यस्य वशे च लोकः यो नामभिर्वाचि जनान् निजायां पत्नादिधन्यामिव धाम बिर्गाः यस्मै बलिं तयिमे नाम कर्म निबन्धबत्ता चकितावगन्ति अहं महेन्द्रो निरुति प्रचेता सोमोऽग्निनिरिष भवनोर्गो विरिञ्जग आदित्य विश्वे वशबोधसाध्या मरुद्गणा रुद्रगणाश विश्रिताः अन्ये च ये विश्वसृजो मरेशा भृक्वादयो स्पृष्टरजस्तमस्ताः यस्येगितं न विदो स्पृष्टमायाः स्वद्वर्तदाना अभिकं दयोन्ये यं वै न गोपीर्मनसा शुभिर्वा कृता गिरा वाशुप्रदो विचक्षते आत्मानमन्तर्कृति चन्दमात्मानं चक्षुर्यदैवाकृतयस्ततः परं तस्यात्ममतन्त्रस्य हरेरधीशितुः परस्य मायाधिपतेर्महात्मनः प्रायेण दूता इक वै मनोहराश्चरन्ति तत्रूपगुणस्वभावाः भूतानि विष्णु सुरपूजितानि दुर्दर्शलिङ्गानि महाद्भुतानि रक्षन्ति तद्भक्तिमदपरेभ्यो मत्तच्च मध्यानद सर्वतश्च धर्मं तु साक्षात् भगवत्प्रणीतं न वै विदुर्ऋषयो नाभिदेवाः न सिद्धमुख्या असुरा मनुष्याः कुतश्च विद्याधरचार